नमो नमः। भवतां सर्वेषां स्वागतम्। अनुवर्तयामः अस्माकं पठनं वाल्मीकिरामायणं बालकाण्डं। तत्र सर्गः 54 इति मन्ये। यत्र वसिष्ठः सुखेन याच्यमानं कामधेनुं न ददाति इति मनसि आनीय बलात् तस्याः अपहारः विश्वामित्रेण कामधेनोः विश्वामित्रात् पलायनं स्वस्थान आगमनोत्तरं वसिष्ठान्तिके वसिष्ठसमीपम् आगच्छति कामधेनु। तत् कृत प्रार्थनावर्णनम् अथ च परबलार्दने इत्युक्ते शत्रुबलसूदनं नाशनम् इति। शत्रुबलनाशनं बलं सृजस्व इति वसिष्ठः उक्तिः ताम् उक्तिम् अनुसृत्य हुम्भावेन एव बलिनां सृष्टिः इति सैन्यानां सृष्टिः। तज्जनितविश्वामित्रयोधस्त्रासः विश्वामित्रसैन्यं भयकम्पितम् अभवत्। कामधेनोः भिन्नेभ्यः शरीर अवयवेभ्यः अनेके योधाः सृष्टाः। तत् वयं पठिष्यामः। आदौ मङ्गलश्लोकः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ श्री गणेशाय नमः। ओम श्री सरस्वत्यै नमः। ओम श्री गुरुभ्यो नमः। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। सुप्रभाता निशा राम पूर्वा संध्या प्रवर्तते उत्तिष्ठोत्तिष्ठ भद्रं ते गमनाय अभिरोचय कौसल्या सुप्रजा राम पूर्वा संध्या प्रवर्तते उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमान्निकम् उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। अकर्दममिदं तीर्थं भरद्वाज निशामया रमणीयं प्रसन्नाम्बु सन्मनुष्यमनो यथा मानिषाद प्रतिष्ठां त्वमगमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकम् अवधीः काममोहितं न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमां स्थास्यन्ति गिरयः यावत् सरितश्च महीतले रामायण कथा तावत् लोकेषु प्रचरिष्यति रामस्य च कथा यावत् त्वत्कृता प्रचरिष्यति तावत् ऊर्ध्वमदश्च त्वं मल्लोकेषु निवत्स्यसि। सूर्यस्यापि भवेत् सूर्यो ह्यग्नेरग्निः प्रभोः प्रभुः श्रिया श्रीश्च भवेदग्र्या कीर्त्या कीर्ति क्षमा क्षमा दैवतं दैवतानां च भूतानां भूतसत्तमः तस्य के ह्यगुणा देवी वने वाप्यथवा पुरे। चतुष्पञ्चाशः सर्गः। कामधेनुं वसिष्ठोऽपि यदा न त्यजते मुनिः तदा अस्य शबलाम् इत्युक्ते कामधेनुं राम विश्वामित्रः अनुकर्षति इत्युक्ते बलात् पीडयन्तः ते हरति अपहरति कामधेनुम् इति अस्ति। तत्र निर्धूय तान् सर्वान् इत्युक्ते सर्वान् निर्धूय इत्युक्ते यदा वयं वनं गच्छामः तत्र पुष्पाणि पश्यामः तदा किं भवति भ्रमरः आगच्छति चेत् अस्माकं नासिका समीपे वा अथवा
नेत्रसमीपे वा भ्रमरः आगच्छति चेत् भवन्तः किं कुर्वन्ति? हस्तेन हस्तं चालयन्ति किल, इतस्ततः हस्तं चालयित्वा निर्धूय भ्रमरं वनं गच्छति किल। तथैव सैन्यं सर्वं निर्धूय कामधेनुः अपि वसिष्ठं समीपं गच्छति, वसिष्ठस्य समीपं गच्छति, निर्धूय सर्वान् तान् गच्छति। निर्धूय इत्युक्ते एवं तस्य शृङ्गद्वयमपि भवति शिरसि, पुनः पादचतुष्टयमपि भवति। एवं तत् उपयोगं कृत्वा निर्धूय तथा गच्छति। अत्रैव वयं महाभारते अपि एकवारं पश्यामः कथं तत्र वर्णनमस्ति इति। शीघ्रं पश्यामः, अति दीर्घम् अत्र न स्थास्यामः। यदि भवन्तः इच्छन्ति तत्र आदिपर्वणि 1 तत्र अध्यायः 173-174 समीपे अत्र अर्जुनः गन्धर्वयोः संवादं भवति। अर्जुनः आश्चर्यं प्राप्नोति, तपसा निर्जितौ शश्वत अजेयौ अमरौ वसिष्ठ कथायां तत्र अर्जुनः वदति जात कौतूहलो अतीव वसिष्ठस्य तपोबलात् इति अस्ति। तत्र क्षत्रियबलम् अधिकं वा तपोबलम् अधिकं वा इति प्रश्नः भवति। तत् कथा बहु आश्चर्यमस्ति। तत् कथं सैन्यं क्षत्रियं सर्वं बलमपि न तपोबलात् अधिकं नास्ति इति अत्र कथा सारांशः अस्ति। परन्तु बहु सुन्दरमस्ति तत्। तत् पृच्छति अर्जुनः, तदानीं गन्धर्वः उवाच इति तत्र कथयति पुराणम् एतत्। वसिष्ठ विश्वामित्र संवादः इति आख्यानं पुराणम्। इत्युक्ते रामायणे महाभारते अपि ततोपि पूर्वं पुराणम् आसीत् इति अर्थः। अस्माकं रामायणं महाभारतं धर्मशास्त्रं यथा पुराणमस्ति, तथैव तेषु दिनेषु यदा रामायणकथा महाभारतकथा कथनसमये एतदासीत्। अस्तु, अत्र पश्यन्तु। कन्याकुब्जे अत्र भवति, कथा अत्र आरब्धं भवति। कन्याकुब्जे महान् आसीत् पार्थिवः भरतर्षभ। महाराजा आसीत्, महान् पार्थिवः इत्युक्ते महाराजा इति अर्थः। महान् आसीत् पार्थिवः भरतर्षभ। गाधिः, गाधि इति विश्रुतः लोके। गाधिः कः? कुशिकस्य पुत्रः, आत्मसम्भवः। तस्य धर्मात्मनः पुत्रः समृद्धबलवाहनः विश्वामित्रः इति ख्यातः बभूव रिपुमर्दनः। विश्वामित्रः इति प्रसिद्धः आसीत्, बभूव। रिपुमर्दनः इत्युक्ते शत्रुसूदनः, शत्रुघ्नः इति रिपुमर्दनः। स चरति स्म सहामात्यः इत्युक्ते मन्त्रिभिः सह मृगयां गहने वने भयङ्करे अत्यन्तं वनं यत्र भवति तत्र मृगयां चरति। मृगान् विध्यन् इत्युक्ते बाणैः विध्यति मृगान्। वराहांश्च रम्येषु मरुधन्वसु भूमिषु, धन्वसु मरुधन्वसु इत्युक्ते भूमिषु, रम्येषु भूमिस्थलेषु। व्यायामकर्षितः सो अथ मृगलिप्सुः पिपासितः। पिपासा क्षुद् इति भवति। आजगाम नरश्रेष्ठ वसिष्ठस्य आश्रमं प्रति। तम आगतम् अभिप्रेक्ष्य वसिष्ठः श्रेष्ठभाग ऋषिः विश्वामित्रं नरश्रेष्ठं प्रतिजग्राह पूजया प्रतिगृह्णाति अतिथिं विश्वामित्रं। कः? वसिष्ठः। पाद्यम् अर्घ्यम् आचमनीयम् एतैः तं स्वागतेन च भारत। पाद्यार्घ्याचमनीयैः तं स्वागतेन च भारत। तथैव परिगृह्णाति वन्येन हविषा तदा। एतत् तस्य अथ कामदुग्धेन वसिष्ठस्य महात्मनः उक्ता
कामान् प्रयच्छ इति सा कामान् दुह्यते सदा सर्वदा कामान् ददाति यत् यत् इष्यते तत् तत् ददाति कामधेनुः उदाहरणं बाष् निष्ठाना निष्ठानानि च सूपांश्च दधिकुल्यास्तथैव च इत्युक्ते उत्तमोत्तम अन्नानि सूपांश्च कूपांश्च दधि दधि सम्पूर्णान् गुलानां राशयः तथा भोजनानि महार्हाणि इत्युक्ते श्रेष्ठयुक्त भोजनानि हाई क्वालिटी इत्यर्थः महार्हाणि भोजनानि तत्र तत्र सहस्रशः सैन्यं सहस्रशः भवति इति कारणात् पुनः पेयानि अपि इक्षून् मधूनि लाजांश्च बहुविधानि वस्त्राणि अपि महार्हाणि कम्बलानि अपि तेषां पात्राणि वस्त्राणि सर्वं तत्र सृजति कामधेनुः ग्राम्यारण्याश्चैव औषधीश्च दुदुहे पय एव च षड्रसोपेतम् अतिरुचिकरं भोजनं अमृतनिभम् अमृतसन्निभम् अमृतसमानं रसायनम् अनुत्तमम् अत्युत्तम भोजनं भोजनीयानि पेयानि भक्ष्याणि विधानि च लेह्यान्यमृतकल्पानि अमृतकल्पानि इत्युक्ते अतीव चोष्याणि च तथा अर्जुन रत्नानि च महार्हाणि वासांसि वासांसि वस्त्राणि विविधानि च तैः कामैः सर्वसम्पूर्णैः पूजितश्च महीपतिः समात्यः सबलश्चैव तुतोष संतोषं प्राप्नोति अत्यन्तं सन्तुष्टः भृशं तदा षडुन्नतं सुपार्श्वोरुम् अतिसुन्दरं गौः कामधेनुः उन्नतं षडुन्नतां सुपार्श्वोरुं पृथुपञ्चसमावृतां मण्डूकनेत्रां यथा मण्डूकः भवति बेकः तथा नेत्रमपि सुन्दरं भवति स्वाकारां पीनोघस अनिन्दिताम् अतिसुन्दरं गौः भवति गां दृष्ट्वा सुवालाधिम् इत्युक्ते पृच्छमपि अतिसुन्दरं भवति शङ्कुकर्णां चारुशृङ्गमपि अतिसुन्दरं भवति मनोरमां पृष्ठायतशिरोग्रीवां शिरः ग्रीवः सर्वम् अतिसुन्दरं भवति विस्मितः सः अभिवीक्ष्य तां विश्वामित्रः ताम् अभिवीक्ष्य अभिनन्द्य ते प्रशंसं कृत्वा स तां नन्दिनीं राजा विश्वामित्रः गाधिनन्दनः अब्रवीत् च वृषं तुष्टः अत्यन्तं तुष्टः स राजा तं ऋषिं तदा अर्बुदेन गवां ब्रह्मन् मम राज्येन वा पुनः नन्दिनीं सम्प्रयच्छस्व भुङ्क्ष्व राज्यं महामुने इति वदति अर्बुदेन इत्युक्ते 10 कोटि इत्युक्ते 100 मिलियन् गवां गावः तावत् संख्याकम् अर्बुदेन गवां ब्रह्मन् मम राज्येन वा राज्यमपि राज्यस्य भागमपि पुनः ददामि नन्दिनीं ददातु इति वदति सम्प्रयच्छस्व प्रयच्छतु इत्युक्ते ददातु आनन्दमपि प्राप्नोतु मम राज्य श्रियम् अपि इत्युक्ते मम राज्ये अत्यन्तं धनं भूमि सर्वं भवति किल बहु गावः भवन्ति अश्वाः भवन्ति गजाः भवन्ति धनमपि भवति तत् सर्वं यावत् इष्टं तत् स्वीकरोतु इति वसिष्ठ उवाच देवता अतिथिपितरतं याज्यार्थं च पयस्विनी अदेया इत्युक्ते न देयं न दातव्या नन्दिनी इति वदति अदेया नन्दिनी इयं वै राज्येनापि तव राज्येनापि न ददामि इति वदति तदा एषः वदति विश्वामित्रः रत्नं हि भगवन् एतत् कामधेनुः रत्नमिव राजा कीदृशः अस्ति रत्नहारी यत्र यत्र धनं भवति तत्र धनहरणं सैन्यं युद्धं कृत्वा तत् राजधर्म किल अतः अहं क्षत्रियः अस्मि भवान् विप्रः भवान् केवलं विप्रः अहं क्षत्रियः इत्युक्ते अहं बलवान् अस्मि इति वदति विश्वामित्रः
विप्रः तपस्वाध्याय साधनः, भवान् तु केवलं तपस्वाध्याय साधनः, ब्राह्मणेषु कुतः वीर्यम्? इत्युक्ते ब्राह्मणेषु कुतः बलं, बलं कुत्र अस्ति इति वदति। ते ब्राह्मणाः भवादृशाः वसिष्ठाः प्रशान्तेषु धृतात्मसु, इत्युक्ते आत्मसंयमनं कृत्वा प्रशान्तजीवनं कुर्वन्ति किल, तत्र कुतः वीर्यं, बलं कुत्र अस्ति इति वदति। अर्बुदेन गवां यस्त्वं न ददासि मम ईप्सितं, मम ईप्सितं, मम इच्छा अस्ति नन्दिनीं स्वीकर्तुं, परन्तु भवान् वदति अर्बुदेन गवामपि 10 कोटि गवां संख्याकं तत् ददामि इति वदामि चेदपि त्वं न ददासि इति वदति। स्वधर्मं न प्रहास्यामि इति वदति। अहं मम स्वधर्मं किं, रत्नमसि चेत् हरतु इति मम स्वधर्मं, नेष्यामि च बलेन गाम् इति। नेष्यामि बलेन, बलात् गां हरामि इति वदति, अपहरामि इति वदति। क्षत्रियोऽस्मि न विप्रोऽहम्, अहं विप्रः ब्राह्मणः नास्मि, अहं क्षत्रियः अस्मि। बहुवीर्योऽस्मि, अहं बहुबलयुक्तः अस्मि धर्मतः इति वदति। धर्मतः इत्युक्ते सैन्यम् इत्यादिकं सञ्चयनं कृतवान् वर्षेभ्यः, बहुभ्यः वर्षेभ्यः। तस्मात् भुजबलेन इमां हरिष्यामि, इह पश्यतः, भवान् पश्यन् भवतु, अहम् एतत् इतः अपहरामि, हरिष्यामि इति वदति। वसिष्ठ उवाच अत्र हव्यं च कव्यं च प्राणयात्रा तथैव च, इत्युक्ते यज्ञकार्यं प्राणयात्रा सर्वं कार्यम् आयत्तम् अग्निहोत्रं च आनित्यं च न संशयः बहुना किं सर्वमत्र कामधेनैव कारणं, किं बहुना किं प्रलापेन न दास्ये कामदोदिनी इति वदति, न दास्ये इति वदति। बलस्तश्चासि राजा च बहुवीर्यश्च क्षत्रियः, अहं जानामि बहुवीर्यश्च क्षत्रियः, यत्तेजसि तथा कुरु इति वदति। कुरु, करोतु करोतु, यत्तेजसि तथा क्षिप्रं कुरु, शीघ्रं करोतु इति वदति। मा त्वं विचारय किमर्थं विलम्बः, पश्यामि कथं स्वीकरोति इति वदति। मा त्वं विचारय, गन्धर्व उवाच एवम् उक्तस्तथा पार्थ विश्वामित्रो बलादिव हंसचन्द्र प्रतीकाशं, हंसचन्द्र प्रतीकाशाम् इत्युक्ते सौन्दर्यं, नन्दिनी सौन्दर्यं वदति, कथं अत्यन्तं पवित्रमपि, हंसचन्द्र सन्निभं तां जहार हरति गां, सा तदा ह्रियमाणापि विश्वामित्र बलैः बलात् कषादण्ड प्रणुदितां। कषम् इत्युक्ते भवन्तः रथसारथिः अश्वान् चोदयति किल, अश्वान् कथं चोदयति, एकं ताडयति, केन ताडयति सः, कषेन ताडयति, स्मरन्ति भवन्तः, रथसारथि अश्वसारथि गज, कषं तत्र स्वीकृत्य अति पीडनं भवति, तत्र अतः जन्तोः पीडनं भवति किल। अस्तु, दण्डमपि स्वीकृत्य प्रणुदिताम् इत्युक्ते अत्यन्तं पीडयन्ति। काल्यमानाम् इतस्ततः, काल्यमानाम् इत्युक्ते ते रज्जुं स्वीकृत्य एकः सैन्यः इतः कर्षति बलेन, अन्यः सैन्यः अन्यां दिशं कर्षति, एवं काल्यमानः इतः ततः। हम्भायमाना कल्याणी, किं वदति, हम्भा इत्येव वदति, हम्भायमाना कल्याणी वसिष्ठस्य अथ नन्दिनी आगम्य अभिमुखी पार्थ, वसिष्ठस्य मुखे मुखं कृत्वा तिष्ठति, तस्थौ भगवत् उन्मुखी, अत्र उन्मुखी इत्युक्ते किञ्चित् मुखम् उपरि उन्नयति, वसिष्ठमुखे। वृषं च ताड्यमाना, अत्यन्तं पीड्यमाना सा नन्दिनी, जगाम आश्रमात् ततः, आश्रमात् वसिष्ठसमीपं गच्छति, सा तु तेषां बलात् नन्दिनी
बलानां भरतर्षभ विश्वामित्र भयोद्विग्न वसिष्ठं समुपागमत्। विश्वामित्र भयं भवति, वसिष्ठं प्रति आगच्छति। तदा वसिष्ठः किं वदति? शृणोमि ते रवं भद्रे इति वदति। रवम् इत्युक्ते शब्दं, कीदृशं शब्दं? रोदनशब्दम्। अत्यन्तं दया युक्तं वाक्यम् एतत्। शृणोमि ते रवं भद्रे विनदन्त्याः पुनः पुनः। पुनः पुनः शोकं दुःखं भवती वदति, अहं तत् शृणोमि। ह्रियसे त्वं बलात् भद्रे, हे कल्याणी, हे भद्रे। हरन्ति, ह्रियसे विश्वामित्रेण नन्दिनी, विश्वामित्रः अपहरति बलात्। किं कर्तव्यं मया तत्र? क्षमावान् ब्राह्मणो हि अहम्। इत्युक्ते मम समीपे क्षमाबलमेव अस्ति, तादृश सैन्यबलं नास्ति किल इति वदति। यदि बलमस्ति चेत् मम क्षमाबलमेव अस्ति इति वदति। अहं किं करोमि, किं कर्तव्यं मया इति वदति। अति अत्युत्तम वाक्यमेतत्। वसिष्ठः इति वदति। गन्धर्व उवाच स भयान् नन्दिनी तेषां बलानां भरतर्षभ विश्वामित्र भयोद्विग्ना वसिष्ठं समुपागमत्। एतत् सर्वं कषाग्रदण्डाभीतां क्रोशन्तीं माम् अनाथवत्। अनाथवत् यथा मम नाथः वसिष्ठः अस्ति, परन्तु तथापि अनाथवत् पीडयन्ति इति। विश्वामित्र बलैः घोरैः भगवन् किम् उपेक्षसे? किमर्थम् उपेक्षसे इत्युक्ते किमर्थं भवान् किमपि न करोति इति गौः उवाच। भवान् किमर्थं तूष्णीमस्ति, किमर्थं किमपि न करोति इति वदति। गन्धर्व उवाच नन्दिन्याम् एवं क्रन्दन्त्यां दर्शितायां महामुनिः न चुक्षुभे तदा। किञ्चिदपि न चलति ततः, एवं तिष्ठति, पर्वतः इव तिष्ठति। धैर्यात् न चचाल धृतव्रतः। धृतव्रतः वसिष्ठः धैर्यात् तथैव तिष्ठति। न चलति इत्युक्ते न कम्पते, पर्वतः इव तिष्ठति तथा, अचलः इव। क्षत्रिया वसिष्ठ उवाच, एतत् पश्यन्तु, क्षत्रियाणां बलं तेजः ब्राह्मणानां क्षमा बलम्। अति सुन्दरम् एतत्। क्षत्रियाणां बलं तेजः, तेजोबलं, ब्राह्मणां तु क्षमा एव बलं। क्षमा मां भजते, क्षमा मां सेवते, यस्मात् गम्यतां यदि रोचते। यदि भवती इच्छति तर्हि गच्छतु इति वदति। कः? वसिष्ठः। इत्युक्ते क्षमा बलं यावत् भवति, नन्दिनी सर्वं त्यक्तुं शक्नोति क्षमायां। नन्दिनी वदति, किं नु त्यक्ता अस्मि, अहं त्यक्ता वा भवता इति वदति। भगवन् यत् एवं त्वं प्रभाषसे, एतादृशवचनं किमर्थं वदति? भवान् मां त्यजति वा इति वदति। अत्यक्ता अहं त्वया ब्रह्मन् नेतुं शक्या न वै बलात् इति वदति। यदि अहम् अत्यक्ता भवता इत्युक्ते त्वया, यदि भवान् मां न त्यजति, ब्रह्मन् एषः मां नेतुं न शक्नोति बलात् अपि इति वदति नन्दिनी। अत्यक्ता अहं त्वया ब्रह्मन् नेतुं शक्या न वै बलात्। वसिष्ठ उवाच न त्वां त्यजामि कल्याणी इति वदति। एतत् श्रुत्वा अतीव भयङ्कररूपं धरति नन्दिनी। इत्युक्ते सैन्यं सृजति इदानीं युद्धं कारयितुं नन्दिनी। तादृश इत्युक्ते वसिष्ठस्य आज्ञा एव प्रतीक्षते। इत्युक्ते नन्दिनी, भवान् वदतु, अहं न त्यजामि, अहं सैन्यं सर्वं नाशयामि इति वदति। वसिष्ठः वदति न त्वां त्यजामि कल्याणी। एतत् पर्याप्तं भवति तस्य, नन्दिन्याः। स्थीयतां यदि शक्यते, भवती कृपया तिष्ठतु यदि शक्यते इति वदति। दृढेन दाम्ना बद्ध्वा एष वत्सः ते ह्रियते बलात्।
लघु वत्सः अपि भवति धेनोः, तदपि ते हरन्ति सैन्यजनाः। दाम्ना इत्युक्ते रज्जुना, येन केनापि उपायेन त्वया वासः निवार्यतां, वत्सः निवार्यताम् इत्युक्ते रक्षताम् इति। स्थीयताम् इति तत् श्रुत्वा गन्धर्व वदति तत् पर्याप्तं भवति नन्दिन्याः। स्थीयताम् इति तत् श्रुत्वा वसिष्ठस्य पयस्विनी ऊर्ध्वाञ्चितशिरोग्राव प्रबभौ रौद्रदर्शना इति। क्रोधरक्तेक्षणा सा गौरुहंभारवघनस्वना विश्वामित्रस्य तत्सैन्यं व्यद्रावयत सर्वशः इत्युक्ते व्यद्रावयत इत्युक्ते chased every sainyam, every sainyajanam, like every sainyajanam, ekaikam api vidraveta, chases everybody like that. That is how powerful Nandini becomes. Krodha raksha. So it goes on and on. So that is the essence there. And here also it is described in a little different way, but I wanted to show you that comparison. Okay, let's go back to our Ramayana. अत्रापि कामधेनुं वसिष्ठोऽपि यदा न त्यजते मुनिः तदा अस्य शबलां राम विश्वामित्रो अन्वकर्षत। यदा न ददाति तदा विश्वामित्र नीयमाना तु शबला राम राज्ञा महात्मना दुःखिता चिन्तयामास रुदति शोककर्षिता परित्यक्ता वसिष्ठेन किमहं सुमहात्मना इति चिन्तयति। अहं परित्यक्ता वा इति चिन्तयति। या अहं राजभृतैर्दीना ह्रियेय वृषदुःखिता, अहम् अत्यन्तं दुःखेन परितप्ता, कथम् अहं परित्यक्ता वा महात्मना वसिष्ठेन इति चिन्तयति। किं मया अपकृतं तस्य महर्षेः भावितात्मनः उत्तमोत्तम गुणयुक्तः सः वसिष्ठः महर्षेः किमहम् अपकारं कृतवान् इति चिन्तयति। मया किमपि अपकृतं वा इत्युक्ते अहं किमपि अपकारं कृतवान् वा वसिष्ठस्य, किमर्थं मां त्यजति इति रोदति नन्दिनी कामधेनु। यत् माम् अनागसम् इत्युक्ते अपराधरहितं किमपि पापम् अहं न कृतवती, किमर्थं मां त्यजति, यन्माम् अनागसं दृष्ट्वा भक्तां त्यजति। अहं भक्ता अस्मि वसिष्ठस्य, यत् आज्ञापयति मम गुरुः वसिष्ठः तत्तत् करोमि, अहं भक्ता अस्मि, कथं त्यजति धार्मिकः माम् इति चिन्तयति। इति संचिन्तयित्वा तु निश्वस्य च पुनः पुनः इति निश्वस्य च पुनः पुनः इत्युक्ते कष्टम् आगच्छति चेत् किं करोति, निश्वसन्ति किल। जगाम वेगेन तदा वसिष्ठं परमौजसं, गच्छति वेगेन वसिष्ठं प्रति, निर्धूय तान् तदा भृत्यान् शतशः शत्रुसूदना, जगाम अनिलवेगेन पादमूलं महात्मनः शबला। पादमूलम् इत्युक्ते वसिष्ठपादसमीपे गच्छति इति अर्थः। महात्मनः इत्युक्ते वसिष्ठस्य। अत्र किं भवति महाभारते, उन्मुखी भवति, मुखे मुखं स्थाप्य पृच्छति प्रश्नं, त्यक्ता वा अहम् इति। शबला स रुदन्ति क्रोशन्ति च इदमब्रवीत्, इदं वदति। वसिष्ठस्य अग्रतः स्थित्वा रुदन्ति मेघनिस्वनः, शब्दं तथैव भवति खलु, इति मेघनिस्वनाः, मेघ शब्दवत् तथा निस्वनः इत्युक्ते शब्दः। भगवन् किं परित्यक्ता त्वया अहं ब्रह्मणः सुता, हे ब्रह्मसुता अहं किं परित्यक्ता वा त्वया इति वदति। यस्मात् राजभटाः इत्युक्ते राजसैनिकाः, भटाः, यस्मात् कस्मात् कारणात् इति पृच्छति। भटाः मां हि नयन्ते त्वत्सकाशतः, त्वत्समीपतः मां किमर्थं नयन्ति, भवान् त्यक्तवान् वा माम् इति पृच्छति। एवमुक्तस्तु ब्रह्मर्षिः इदं वचनम् अब्रवीत्, वसिष्ठः इदं वचनम् अब्रवीत्। शोकसन्तप्तहृदयां
अत्यन्तं नन्दिनीं शोकसन्तप्तहृदयां दृष्ट्वा प्रियाम् इव, तदर्थमेव स्वसारमिव इत्युक्ते स्वबन्धुजनम् इव, स्वसारमिव इत्युक्ते यथा भगिनी यथा बन्धुजनः तथा दुःखितां तथा न त्वां त्यजामि कल्याणी, पूर्वमपि उक्तं किल, न त्वां त्यजामि शबले नापि मे अपकृतं त्वया, भवती किमपि अपकारं न कृतवती, नापि मे अपकृतं त्वया, एष त्वाम्, एष इत्युक्ते एष विश्वामित्रः त्वां नयते राजात् बलात् मत्तः, किमर्थम् इत्युक्ते सः चिन्तयति स्वयं महाबलः इति वदति। पुनः वदति न हि तुल्यं बलं मह्यं राजा तु अद्य विशेषतः, अद्य विशेषतः राजा अस्ति किल सः, तस्य तुल्यं मम बलम् अस्ति वा इति पृच्छति वसिष्ठः। न हि तुल्यं बलं मह्यं राजा तु अद्य विशेषतः, बली राजा इत्युक्ते बलवान् राजः, क्षत्रियश्च पृथिव्याः अपि पतिः एव च किल, अतः तस्य बलम् अधिकम् अस्ति किल इति वदति। इयम् अक्षौहिणी, अक्षौहिणी इत्युक्ते अतीव विस्तृतं सैन्यं, सहस्रशः लक्षशः सैन्यं यत् भवति, पूर्णा गज अश्वरथ आकुला संबद्धा, गजा गजवाजिरथाकुला हस्तिध्वज समाकीर्णा, सर्वत्र सैन्यमस्ति अत्र, अश्वाः गजाः, तेन असौ बलवत्तमः, तेन कारणेन असौ इत्युक्ते एषः विश्वामित्रः बलवत्तमः, अत्यन्तं बलवत्तमः स महाराजा। एवमुक्ता नन्दिनी वसिष्ठेन प्रत्युवाच विनीतवत्, विनयेन किं वदति, वचनं वचनज्ञा सा इत्युक्ते बहु सुन्दरं वचनं वदति इदानीं, किमर्थम् इत्युक्ते सा वचनज्ञा, जानाति किं वक्तव्यम् इति। ब्रह्मर्षिं वदति, अतुलप्रभम्, अतुल इत्युक्ते अत्यन्तं श्रेष्ठं वसिष्ठं ब्रह्मर्षिं वदति, किं वदति पश्यन्तु भवन्तः। न बलं क्षत्रियस्य आहुः, आहुः इत्युक्ते वदन्ति, क्षत्रियस्य बलं किमपि नास्ति इति वदति। अत्र वसिष्ठः चिन्तयति पश्यतु क्षत्रियस्य बलम् इति चिन्तयति, नन्दिनी शबला गौः वदति किमपि नास्ति बलं तस्य इति वदति। न बलं क्षत्रियस्य आहुः, ब्राह्मणाः बलवत्तराः इति वदति, ब्राह्मणाः बलवत् अधिकतरं बलं ब्राह्मणानामेव भवति इति वदति। ब्रह्मन् ब्रह्मबलं दिव्यम् इति वदति, भवान् न जानाति भवतः बलम् अतिदिव्यम् इति वदति। क्षात्राच्च बलवत्तरं, क्षात्रबलात् च अधिकं, तरम् इत्युक्ते अधिकं, बलवत्तरम् इति वदति, बलवत् अधिकं, यदा यदा अधिकं, तरप्तमः इति अस्ति। अप्रमेयं बलं तुभ्यं, बलम् अप्रमेयं समानमेव नास्ति, तुभ्यं न त्वया बलवत्तरः, बलं तव अप्रमेयमस्ति, सः बलवत्तरः नास्ति, विश्वामित्रः भवतः बलात् अधिकं तस्य बलं नास्ति इति वदति। विश्वामित्रो महावीर्यः तेजः तव दुरासदं, महावीर्य तेजः तस्य विश्वामित्र बलं, विश्वामित्रः महावीर्यः, सत्यं महावीर्यः एव, परन्तु तव बलं यदस्ति तत् दुरासदम् इति वदति। नियुङ्क्ष्व मां महातेजः त्वं ब्रह्मबलसंभृतां, ब्रह्मबल तेजः भवतः अन्तरङ्गे अस्ति, संभृताम् इत्युक्ते युक्तां, भवान् ब्रह्मबल संयुक्ताम् अस्ति, अतः माम् आज्ञापयतु, नियुङ्क्ष्व इत्युक्ते नियोजयतु, तस्य केवलम् आज्ञापयतु, अहं किं करोमि, तस्य बल दर्पं
प्रयत्नं दर्पं मानं सर्वं नाशयामि दुरात्मनः इति वदति कोपेन। दुरात्मा सः विश्वामित्रः, तस्य बलमहं नाशयामि इति वदति। इत्युक्तः तया रामवसिष्ठः तु महायशाः अस्तु सृजस्व इति वदति। सृजस्व इत्युक्ते अस्तु सृष्टिं करोतु इति वदति। तदा उवाच बलं परबलार्दनं। तदा वसिष्ठः वदति सृजस्व बलं, कीदृशं सैन्यं सृजतु, यथा परबलार्दनम् इत्युक्ते शत्रुसैन्य नाशनं, यथा शत्रुसैन्य नाशनं भवति तथा सृजतु भवती अपि सैन्यम् इति आज्ञापयति। तस्य तद्वचनं श्रुत्वा सुरभिः सा असृजत्। तदा इत्युक्ते सा सृजति। तस्याः हुंभारवोत्सृष्टाः, केवलं हुंभार करोति, मुखात् शतशः सैन्याः, पल्लवाः इत्युक्ते श्रेष्ठयोधाः ते, सैनिकाः। शतशः नृप इत्युक्ते अतीव संख्या, सृष्टिः संख्याकं तत्र सृजति सा। नाशयन्ति बलं सर्वं विश्वामित्रस्य पश्यतः। ते सर्वे सैनिकाः आगच्छन्ति तस्मात् बलं सर्वं विश्वामित्रस्य पश्यतः। स राजा परमक्रुद्धः। इदानीं स राजा विश्वामित्रः क्रुद्धः भवति अतीव। क्रोधविस्फारिते क्षणः, क्रोधेन तस्य नेत्रं विस्फारितं भवति, विस्तीर्णं भवति। आहा कथम् एतत् इति। इतोपि युयुत्सुः भवति, युद्धं कर्तुम् इतोपि सिद्धः भवति। पल्लवान् नाशयामास शस्त्रैः उच्चावचैरपि। शस्त्रैः इत्युक्ते बाणैः, अन्यैः शस्त्रैः, आयुधैः। उच्चावचैः इत्युक्ते आर्डिनरी एक्स्ट्राऑर्डिनरी इत्युक्ते वेरैटी इति अर्थः। उच्चावचैः। विश्वामित्रार्दितान् दृष्ट्वा पल्लवान् शतशः तदा भूयः एव असृजत् घोरान् शकान् यवनं मिश्रितान्। एते उत्तमसैनिकाः एते, इत्युक्ते शकाः यवनाः एते सर्वे, तान् उत्तमोत्तमसैनिकान् सृजति इति अर्थः। ते अतीव युद्धं सम्यक् कुर्वन्ति इति अर्थः। विश्वामित्रार्दितान् दृष्ट्वा पल्लवाः अपि, ते अपि उत्तमयोधाः सैनिकाः। शतशः तदा, अतीव संख्याकं, शतशः सहस्रशः तथा सृजति। भूय एव सृजत् घोरान्। घोरान् इत्युक्ते अतीव घोरसैनिकाः भवन्ति, ये युद्धं कुर्वन्ति। शकान् यवनमिश्रितान्। तैः आसीत् संवृता भूमिः। इदानीं तत्र युद्धभूमिः इव भवति। शकैः, पूर्वम् अत्र आश्रमम् आसीत्, इदानीं तत्र युद्धभूमिः भवति। शकैः यवनमिश्रितैः प्रभावद्भिः महावीर्यैः हेमकिञ्जल्कसन्निभैः। यथा सुवर्ण किञ्जल्कम् इत्युक्ते तत्र पुष्पस्य किं भवति, नालं भवति, यत्र सरसि पुष्पं यथा आगच्छति, पद्मम् आगच्छति, तत्र नालं भवति। यदा सुवर्ण सन्निभं भवति तथा सैनिकाः सर्वे अपि तत्र सन्ति, यत् नन्दिनी सृजति बलं तत्। तीक्ष्ण, तीक्ष्ण इत्युक्ते अतितीक्ष्णम्। असि इत्युक्ते खड्गम्, अतितीक्ष्ण खड्गम्। अन्य आयुधैः, पट्टिशधरैः आयुधैः, हेमवर्णाम्बरवृतैः। ते सुवर्णवस्त्रवृतैः आवृतैः बहिरागच्छन्ति नन्दिन्याः। गौः निर्दग्धं तद्बलम्। अत्र पश्यन्तु, गौः इति भवति किल, अत्र भवति गावः भवन्ति,
गोः इति भवति। गोः तथा इत्युक्ते तस्मात् इति अर्थः अस्ति। गोः तस्मात् पञ्चमविभक्ति। गोः सैन्यं सर्वं बहिरागच्छति। तत् बलं सर्वं निर्दग्धं प्रदीप्तैः इव पावकैः ततः अस्त्राणि महातेजा विश्वामित्रः मोचयति मुमोचः अस्त्राणि बहूनि तैः ते यवनकाम्बोजाः बर्बराश्चाकुलीकृताः सर्वमपि ये अस्त्रैः सर्व सैन्यम् आकुलीकृतं भवति इत्युक्ते युद्धं कथं भवति कोलाहलम् अतीव भवति इति अर्थः। इदानीं पञ्चपञ्चाशः सर्गः। ततः तान् आकुलान् दृष्ट्वा विश्वामित्रस्य अस्त्राणि भवन्ति। तेषाम् अस्त्राणां प्रयोगेन मोहं प्राप्नुवन्ति सर्वे। तान् मोहितान् ततः तान् आकुलान् दृष्ट्वा ते अतीव विद्धान् वसिष्ठः चोदयामास कामधुक् सृजयोगतः सृजतु इति पुनः चोदयति प्रेरयति वसिष्ठः। तस्याः हुंकारतः जाताः पुनः सृजति सृष्टिं करोति। काम्बोजा रविसन्निभाः सूर्यसन्निभाः काम्बोजाः इत्युक्ते इतोपि श्रेष्ठसैनिकान् सृजति। ऊधसश्चाथ सम्भूता बर्बराः शस्त्रपाणयः इति सर्वे योधाः। योनिदेशाच्च यवनाः योनिप्रदेशात् यवनाः बहिरागच्छन्ति गोः। शत्रुदेशाच्च शकाः स्मृताः। यवनाः कुतः आगच्छन्ति शरीरभागात्, शकाः कुतः आगच्छन्ति इत्युक्ते पृष्ठभागे। शत्रुदेशः इत्युक्ते यत्र विसर्जनं भवति, मलविसर्जनं भवति, तस्मात् प्रदेशात् शकाः बहिरागच्छन्ति। रोमकूपेषु म्लेच्छाः आगच्छन्ति। रोमकूपः इत्युक्ते रोमकेशानि भवन्ति किल शरीरे, यत्र केशानि उद्भवन्ति ततः म्लेच्छाः बहिरागच्छन्ति। म्लेच्छाः इत्युक्ते अति दारुणयुक्तयोधाः। दारुणम् इत्युक्ते तत्र दया अपि न भवति तेषां, पीडनमेव ते कुर्वन्ति अतीव। नृशंसाः इत्युक्ते अति दारुणः, करुणा किमपि न भवति तत् इति म्लेच्छाः। हारीताः सखिरातकाः तादृशयोधान् सृजति। तैः तन्निषूदितं सर्वं विश्वामित्रस्य तत्क्षणात् विश्वामित्रस्य बलं सर्वं नाशितं। निषूदितम् इत्युक्ते सर्वं मारितं निषूदितं। सपदाति गजं बलं कथमस्ति विश्वामित्रस्य? पदाति इत्युक्ते सैन्यं पद्भ्यां चलति भूमौ। केचन गजस्य उपरि चरन्ति सैनिकाः, केचन साश्वं सरथं रथे, केचन एवम् अक्षौहिणी अपि एवमेव भवति किल। रघुनन्दन दृष्ट्वा निषूदितं सैन्यं वसिष्ठेन महात्मना विश्वामित्रसुतानां तु शतं नानाविधायुधं। तत्र सैन्ये विश्वामित्रसुताः अपि भवन्ति, युद्धं कुर्वन्ति। शतं तस्य सुतानां शतम् इत्युक्ते शतपुत्राः अपि तत्र युद्धं कुर्वन्ति मध्ये, ते अपि भवन्ति इति अर्थः। नानाविधायुधम् अभ्यधावत् सुसंक्रुद्धं वसिष्ठं जपतां वरं। जपतां श्रेष्ठः वसिष्ठः तं प्रति एते सर्वे सैनिकाः अभ्यधावत् इत्युक्ते आक्रमणं कुर्वन्ति। हुंकारेण एव तान् सर्वान् निर्ददाह महान् ऋषिः। वसिष्ठः किं करोति? एकमेव हुंकारं करोति, हुं इति वदति, तावत् पर्याप्तम्।
सर्वे अपि दह्यमानाः भवन्ति अग्निना, तादृश तपोबलं भवति वसिष्ठस्य। ते सा अश्वरथा पदाताः वसिष्ठेन महात्मना भस्मीकृता मुहूर्तेन विश्वामित्रसुताः तथा। तत्र विश्वामित्रसुतानामपि वधः भवति, सैनिकानामपि वधः भवति। दृष्ट्वा विनाशितान् सर्वान् बलं च सुमहायशाः सव्रीडं लज्जा भवति, कथमेतत् अभवत् इति विश्वामित्रस्य चिन्तयाविष्टः विश्वामित्रः अभवत् तदा। मम सैन्यबलं कथमेतत् विनाशितम्, अहं स्वप्ने अपि न चिन्तितवान् इति, कथं पराजयं कथमहं प्राप्तवान् इति आश्चर्यं भवति। समुद्रः इव निर्वेगः, यदा यदा पराजयः भवति कस्यचित् तदा किं भवति, समुद्रः एव निर्वेगः। समुद्रस्य वेगः भवति चेत् जयं प्राप्नोति किल, यदा वेगः न भवति समुद्रस्य तदा पराजयं किल। भग्नदष्ट्रम् इव उरगः, उरगः सर्पः अपि यदा दंष्ट्राणि न भवन्ति, यदा विषमपि तत् कर्तुं किमपि न करोति, सर्वं तत्र भग्नं भवति इति चेत् शक्तिहीनः भवति। तथैव एषः कथं शक्तिहीनः इति वर्णनम्। उपरक्त इव आदित्यः, आदित्यः सूर्यः अपि यदा ग्रहणं भवति, राहुग्रहणं भवति, तदा शक्तिहीनः इव दृश्यते किल। तथैव इदानीं विश्वामित्रः यद्यपि शक्तिमान् तथापि शक्तिविहीनः इव दृश्यते इति अत्र वर्णनम् एतत्। सद्यः झटिति निष्प्रभतां गतः, निष्प्रभताम् इत्युक्ते कान्तिविहीनं गतः भवति। पूर्वं कान्तियुक्तः वीरः आसीत्, इदानीं वसिष्ठस्य तपोबल समीपे तस्य सर्वं कान्ति निष्कासितम् अभवत्। हतपुत्रबलः दीनः, इदानीं हतपुत्रबलः, पुत्रसैन्यं, पुत्रमपि सैन्यमपि सर्वमपि हतं। ततः लूनपक्षः इव द्विजः, इत्युक्ते इदानीं पक्षी, द्विजः इत्युक्ते पक्षी अपि अर्थः अस्ति। पक्षद्वयम् इत्युक्ते तस्य पक्षद्वयेन उड्डयति किल। यदि खड्गेन निकृन्तति चेत् पक्षद्वयमपि नास्ति चेत् कथम् उड्डयति पक्षिः किल। पक्षी कथम् उड्डयनं न शक्नोति किल। अतः लूनपक्ष इत्युक्ते the wings cut down of a bird, शक्तिः न भवति किल। लूनपक्ष इव, लुनाति इत्युक्ते plucked out or cut, that is लुनाति। लूनपक्ष इव द्विजः। हत सर्वबलोत्साहः, सैन्य उत्साहः सर्वमपि हतम् इत्युक्ते नाशितं। हत सर्वबल उत्साहः, बल इत्युक्ते सैन्य, सैन्योत्साहः सर्वं हतम् अस्ति। निर्वेदं समपद्यत, निर्वेदम् इत्युक्ते खेदं दुःखम् अचलनं, केवलं किं करोमि इति तूष्णीं भवति किल, तत्सर्वम् अत्र एवमस्ति। बहु सुन्दरमस्ति तत् वर्णनमपि। समुद्र इव निर्वेगो भग्नदंष्ट्रैव उरगः, उपरक्त इव आदित्यः सद्यः निष्प्रभतां गतः। हतपुत्रबलो दीनः लूनपक्ष इव द्विजः। हत सर्वबलोत्साहः निर्वेदं समपद्यत। संपद्यते इत्युक्ते प्राप्नोति इति अर्थः। निर्वेदं संपद्यते, संप्राप्नोति। सपुत्रमेकं राज्याय पालयति नियुज्य, तस्य बहु पुत्राः अनेके सन्ति किल। तस्य एकं पुत्रं किं करोति, राज्याय पालयतु राज्यम् इति नियुज्य पृथ्वीं क्षत्रधर्मेण वनम् एव अभ्यपद्यत, वनं गच्छति। स गत्वा हिमवत् पार्श्वे किन्नर उरग सेविते
किन्नराः उरगाः सेवन्ते किल हिमवत् हिमालय समीपे तापसः अपि सेवन्ते महादेव प्रसादार्थम् इत्युक्ते शिवस्य प्रसादार्थं तपः तेपे तपः तप्यति महातपाः ईशः विश्वामित्रः महातपाः तपः करोति केनचित् अथ कालेन कालेन किंचित् कालेन केनचित् कालेन देवेशः वृषध्वजः इत्युक्ते महादेवः शम्भुः शिवः दर्शयामास प्रत्यक्षम् आगच्छति वरदः विश्वामित्रं सः वरं ददाति किल शिवः तपः करोति चेत् प्रसादेन वरदः विश्वामित्रं महामुनिं किमर्थं तप्यसे राजन् ब्रूहि यत् ते विवक्षितं यत् इच्छा अस्ति तत् वदतु इति वदति वरदोऽस्मि अहं वरं दातुं सिद्धः अस्मि इति शङ्करः वदति वरः यः ते काङ्क्षितः सो अभिधीयताम् उच्यताम् अभिधीयताम् इत्युक्ते नाम वदतु नामकरणं करोतु किञ्चित् वदतु इति वदति एवमुक्तस्तु देवेन विश्वामित्रः महातपाः प्रणिपत्य महादेवं प्रणामं कृत्वा भूमौ साष्टाङ्गप्रणामं प्रणिपत्य महादेवं विश्वामित्रः अब्रवीत् इदं वदति यदि तुष्टः महादेव धनुर्वेदो ममानघ सांगोपांगोपनिषदः सरहस्यः प्रदीयताम् इतोपि बलं धनुर्वेद बलम् इतोपि ददातु इति पृष्टे भवन्तः अपि यदि भगवान् आगच्छति तत् प्रथमवारं किं वदन्तु प्रणिपत्य महादेवं कृत्वा यदि तुष्टः महादेव यदि प्रसीदः भवान् यदि सन्तुष्टः अस्ति मम भक्तिकारणात् इति वदन्तु परन्तु इच्छा तु भिन्नं भवति भवताम् अत्र विश्वामित्रस्य तु धनुर्वेदो मम अनघ इति वदति हे श्रेष्ठः सांगोपांगोपनिषदः सरहस्यः रहस्यानि अपि तत्र उपनिषत् सांगोपांग इत्युक्ते ब्रह्मर्षिः इदानीं किं चिन्तयति अहं विश्वामित्रः वसिष्ठवत् सांगोपांगोपनिषद रहस्यानि अपि भवतु मम अपि तस्य समानं भवतु इति चिन्तयति तथा बलमपि पृच्छति पुनः यानि देवेषु च अस्त्राणि अस्त्रबलं पृच्छति पुनः अत्रैव दोषं करोति एष विश्वामित्रः स न जानाति भेदः न जानाति अस्त्रबलं तपोबलं भेदः न जानाति दानवेषु महर्षिषु गन्धर्व यक्ष रक्षसु प्रतिभां तु ममानघ तादृशबलं ददातु इति वदति तव प्रसादात् भवतु देवदेव मम ईप्सितम् इति वदति एवमस्तु इति वदति देवेशः वाक्यमुक्त्वा गतः ततः गच्छति शङ्करः प्राप्य च अस्त्राणि देवेशात् विश्वामित्रः महाबलः अतीव दिव्यास्त्राणि प्राप्नोति दर्पेण महता एतत् सम्यक् नास्ति पुनः दर्पम् आगच्छति गर्वं दर्पं मानं दर्पेण महता युक्तः दर्पपूर्णः अभवत् तदा पुनः दर्पपूर्णः अभवत् विवर्धमानः वीर्येण बलेन वर्धते समुद्रः इव पर्वणि समुद्रः यथा वर्धते पर्वणि इत्युक्ते पूर्णिमा अमावास्येषु समुद्रः अत्यन्तं चलनं भवति दर्पेण तथा पूर्णं भवति हतं मेने तदा राम वसिष्ठं ऋषिसत्तमम् इदानीं चिन्तयति वसिष्ठः मम हस्ते हतः इति चिन्तयति वसिष्ठं हतं मन्यते तथा चिन्तयति विश्वामित्रः युद्धार्थं पुनः गच्छति ततो गत्वा आश्रमपदं मुमोच अस्त्राणि पार्थिवः यैः तत् तपोवनं नाम निर्दग्धं च अस्त्रतेजसा तत् तपोवनम् आश्रमं सर्वम् अग्निना अस्त्रैः सर्वं
अस्त्रतेजसा निर्दग्धं भवति, पुनः युद्धं करोति सः आगत्य। उदीर्यमाणमस्त्रम्, अस्त्रं क्षिप्तं भवति किल, उदीर्यम् इत्युक्ते क्षिप्तं। तद् विश्वामित्रस्य धीमतः दृष्ट्वा विप्रद्रुताः भीताः मुनयः शतशः दिशः। अत्र मुनयः कति दिशः ते भीताः धावन्ति, विप्रद्रुताः इत्युक्ते तत्र द्रवन्ति इत्युक्ते शतशः दिशः, एवम् अनेकेषु दिक्षु ते द्रवन्ति इति अर्थः, भयात्। वसिष्ठस्य च ये शिष्याः ये च वै मृगपक्षिणाः पेट्स् इत्यादिकं तस्य भवन्ति किल आश्रमे, तत् सर्वं शिष्याः अपि विद्रवन्ति भयात् भीताः, नानादिग्भ्यः सहस्रशः ते धावन्ति, सहस्रशः धावन्ति। वसिष्ठस्य आश्रमपदम् इदानीं शून्यम् आसीत् महात्मनः, मुहूर्तमिव निश्शब्दमासीत्, निश्शब्दमासीत्। ईरिण सन्निभम्, ईरिण सन्निभम् इत्युक्ते यथा डेजर्टेड् लैंड भवति किल, डेजर्टेड् लैंड मध्ये किमपि तत्र सर्वे त्यजन्ति किल, त्यक्त्वा गच्छन्ति अन्यत्र, यत्र जलं भोजनं सम्पत् सर्वं भवति तत्र गच्छन्ति किल, तथा तत्र शून्यं भवति, निश्शब्दं भवति किल, केवलं वायुः एव शब्दं भवति। तथा ईरिण सन्निभम्, ईरिण इत्युक्ते भूमिभागः। कीदृश भूमिभागः इत्युक्ते यथा कोऽपि तत्र न गच्छति, सर्वे अपि जनाः त्यजति, तत् सितकासु किमपि न भवति इति। ईरिण समान भूमिं यथा निशब्दः भवति, निशब्दमासीत् ईरिण सन्निभम्, शून्यमासीत् महात्मनः वसिष्ठस्य आश्रमपदम्। वदतः वै वसिष्ठस्य मा बैहि इति मुहुर्मुहुः, बहुवारं वदति वसिष्ठः, मा बैहि, भयं मा प्राप्नोतु, एषः किमपि बलं नास्ति तस्य इति वदति विश्वामित्रस्य। नाशयामि अद्य गाधेयम् इत्युक्ते विश्वामित्रस्य कथमहं नाशयामि इत्युक्ते भास्करः निहारमिव। भास्करः प्रातःकाले शैत्यकाले निहारः आगच्छति किल, तुषारः, फाग्, यथा सूर्यकिरणैः सूर्यकिरणाः नाशयन्ति निहारं, तथा अहं विश्वामित्रस्य अस्त्राणि दर्पबलां सर्वम् इदानीं नाशयामि इति। गाधेयं नाशयामि अद्य, आज मैं विनाश करूंगा। एवम् उक्त्वा महातेजा वसिष्ठः जपतां श्रेष्ठः विश्वामित्रं तदा वाक्यं सरोषमिदम् अब्रवीत्। कोपेन वदति, आश्रमं चिरसमृद्धं, बहुदीर्घकालात् वर्धितम् आश्रमं, समृद्धं चिरकालम् आश्रमं, यत् विनाशितवान् असि दुराचारः हि भवान् इति वदति। यत् मूढः तस्मात् त्वं न भविष्यसि इति कोपेन वदति। इत्युक्त्वा परमक्रुद्धः दण्डमुद्यम्य, तस्य हस्ते ब्रह्मबलयुक्तदण्डं भवति, सत्वरः इत्युक्ते शीघ्रं, झटिति, सद्यः। विधूम इव कालाग्निः यमदण्डम् इव अपरम्। कालाग्निः अत्यन्तं दह्यमानः भवति चेत्, अतीव दाहः भवति चेत् कालाग्निः, तत्र धूमः न भवति किल, केवलम् अग्निः एव भवति, किमपि स्मोक् न दृश्यते तत्र, जस्ट स्ट्रेट फायर, नो स्मोक इति अर्थः। दैट इज वेरी पावरफुल स्टेटमेंट, जस्ट फायर नो स्मोक इति। तदेव विधूम इत्युक्ते विना धूमं,
Vina dhuma iva kalagnihi. Like that he becomes powerful. Vasishta. Punaha yama dandamiva aparam. Another yama, like another yama, like tata, that is how he'll strike back. Eva muktau vasishtena vishwamitraha mahabalaha agneyam astram uddishya tishta tishta iti chabraved. Tero tero, and then wait, and he begins to agneyastram kshipati vishwamitraha. Kim uddishya tam Vishwamitra Vasishtam uddishya Agneyastram kshipati. Brahmadandam samudyamya. Vasishta kim karoti? Brahmadandam udyamya. Ityukte upari krutva hastena kaladandam ivaparam Vasishtaha Bhagavan krodhat idam vachanam abravit. Kshatra bandho स्थितः अस्मि ईशा यद् बलं तद् विदर्शय इति वदति. तिष्ठ तिष्ठ इति वदति किल एषः. इत्युक्ते तिष्ठ तिष्ठ इति वदति किल. तदा किं भवति? अहम् अत्र स्थितोऽस्मि इति वदति. अहम् अत्रैव स्थितोऽस्मि, कुत्रापि न धावामि. इत्युक्ते ममापि धैर्यं कथमस्ति पश्यतु इति. स्थितः अस्मि. भवतः यत् बलम् अस्ति तत् इदानीं दर्शयतु इति वदति. बताओ किं, what kind of strength you have, बताओ इति वदति. दर्शय विदर्शय इत्युक्ते दर्शयतु बलं किम् अस्ति, पश्यामि अहमपि अत्रैव स्थितः अस्मि किल, अहं कुत्रापि न धावामि इति वदति. नाशयामि अद्यते दर्पं, चिन्ता मा करोतु, भवतः दर्पं अद्य एव नाशयामि. शस्त्रस्य तव गादिजा, हे गादिजा, हे विश्वामित्र, तव शस्त्रस्य दर्पम् इदानीं नाशयामि इति वदति. क्वच ते क्षत्रिय बलं, क्वच ब्रह्म बलं महत्. कहाँ क्षत्रिय बलम और कहाँ ब्रह्म बलम, बहु दूरमस्ति, भवतः बलं किमपि नास्ति इति वदति वसिष्ठः. पश्य ब्रह्म बलं दिव्यं मम क्षत्रिय अधमः. अधम क्षत्रिय पांसना इत्युक्ते एक क्षत्रिय अधम. इदानीं पश्यतु मम दिव्यं ब्रह्मबलं पश्यतु इति वदति. मम दिव्य बलं ब्रह्मबलं पश्यतु हे क्षत्रियाधम इति वदति. पांसना इत्युक्ते अधम. तस्य अस्त्रं गादिपुत्रस्य घोरम् आग्नेयम् उत्तमं ब्रह्मदण्डेन तत् शान्तम् अग्नेः वेगः इव अम्बसा. यथा अग्नेः वेगं वर्षेण जलेन सर्वं शान्तं भवति, तथा तस्य आग्नेयास्त्रं ब्रह्मदण्डेन शाम्यति इति अर्थः. वारुणं चैव रौद्रं च ऐन्द्रं पाशुपतं तथा ऐशीकम् अपि सः चिक्षेप. इत्युक्ते चिक्षेप इत्युक्ते क्षिपति. कः? कुपितः विश्वामित्रः. गादिनन्दनः इत्युक्ते विश्वामित्रः. पुनः पुनः दारुण अस्त्राणि क्षिपति. यथा आग्नेयं वारुणमस्त्रं रौद्रमस्त्रम् ऐन्द्रमस्त्रं पाशुपतास्त्रम् ऐशीकमस्त्रम् इति मिसैल्स् इव एतत् सर्वं क्षिपति. मानवम् अस्त्रं मोहनम् अस्त्रं गान्धर्वम् अस्त्रं स्वापनम् अस्त्रं जुम्भ्रणं मोहनम् अस्त्रं संतापन विलेपन अस्त्रम्. एतानि सर्वाणि अस्त्राणि. शोषणम् अस्त्रं, यत्र सर्वं शोषणं करोति तादृश अस्त्रं. दारणं, यत्र सर्वं धारयति, ब्रेक्स् एव्रिथिङ्ग्, तादृश वज्रास्त्रं. सुदुर्जयम् अस्त्रं, that is another kind of weapon. All these are astrani. ब्रह्मपाशं कालपाशं वारुणं पाशं, एतानि बहूनि दिव्यास्त्राणि वसिष्ठस्य उपरि क्षिपति एषः विश्वामित्रः. पिनाकमस्त्रं दयितं शुष्काद्रे अशनि, like a thunderbolt, अशनि.
Itani horrible weapons these are. Dandastramata Paishachamapi Kraunchamastram Tataivacha Dharmachakram Kalachakram Vishnuchakram Vayavyam Mathanam Astram Hayashirastatha Shakti Dvayam. This also is a different kind of astram. Kshipati Kankalam Musalam Tata Vaidyadaram Mahastram Cha Kalastram Atha Darunam Trishulam Astram Ghoram Kapalam Atha Kankanam Etani Astrani Chikshepa Sarvani Raghunandana Vasishte Japatam Shreshte Tad Adbhutamiva Abhavat Adbhutamiva Bhavat Tani Sarvani Astrani Kevalam Ekena Dandena Grasate Brahmana Sutaha. He swallows everything like no big deal. Ekena Dandena Grasate Vasishtaha. Teshu Vishwamitra is so powerful that his weapons help Sri Rama to fight Maricha and Subahu. So none of his power. Look at Vasishta. He's a Purohita for Dasharatha. And his power is like he remains calm, but not to be underestimated. Teshu Shanteshu Brahmastram Kshiptavan Gadinandanaha. So he got more angry. He did all the Divyastras, none of them worked. So the final, this is the final, Brahmastram. So because the entire world also will suffer damages with Brahmastram. So one has to be careful to release this because there's a danger of, remember when you take certain medication, there is a side effects like that. Like that, it has a danger of destruction side effects. Teshu shanteshu, istikte anyeshu astreshu shanteshu brahmastram kshiptavan gadhinandanaha Vishwamitra. Tadastram udyatam drushtva. When that is ready and uplifted, devaha sagnipurogamaha Devarshayaha Sambhrantaha, they were all concerned, worried what destruction may happen. Gandharvaha Samahoragaha Trailokyamasit Santrastam. Trailokyamapi idanim. What destruction are we going to see is what they are afraid. Brahmastre Samudirite Samudirite Kshipte. Tadapi astram mahaghoram brahmam brahmena tejasa. Brahma tejaha bhavati kila astre. Tadeva brahmena tejasa. Even that also, tadapi, even that astram also, Vasishtaha grasate sarvam. He swallows it as like no big deal. Brahma dandena raghava. Ekameva sasya brahma dandena grasate itikte nashayati tadapi. Brahmastram grasamanasya vasishtasya mahatmanaha. So all Vasishta did so far is defend. He did not offend anything. Offender was the Vishwamitra. But all he did was defend. And then now he lost. Vishwamitra lost the battle. Brahmastram grasamanasya vasishtasya mahatmanaha trailokya mohanam raudram rupam asit sudarunam. So it was destructive, dangerous, raudram, very, very horrible. Romakupeshu sarveshu vasishtasya mahatmanaha. Romakupaha itukte yatra keshaha udbhavanti sharire vasishtasya tasya sthaleshu sarveshu maricyaha. Marichi itukte kiranaha. So like the rays of fire came out of the pores of the body of Vasishta when he has calmed that Brahmastram also. Nishpetuhu agnehe dhuma kularchitaha. Smoke also came out of his body. This Vasishtasya. Nishpetuhu agnehe dhuma kula architaha.
So Prajwalat Brahmadandascha. Brahmadanda Vasishtha also was on fire. Prajwalat Brahmadandascha Vasishtasya Kara Udyataha. It was held in his hand. Kara Udyataha. Karena Udyataha. Vidhuma iva. Yatra Vidhuma iva Kala Agnihi. Yamadanda iva Paraha. तादृश शक्ति अस्ति यथा विध्रुम रहितः अग्निः इत्युक्ते अतीव दह्यमानः अग्निः इति अस्ति कालदण्डः इव अपरः यथा यमः इव इति नाशकारः तथा तिष्ठति वसिष्ठः इति ततः अस्तुवन् मुनिगणाः वसिष्ठम् मुनिगणाः महर्षयः सर्वे अपि स्तुवन्ति वसिष्ठं किमर्थं तस्य बलं जपतां श्रेष्ठम् अमोघं तस्य बलं ब्रह्मं तेजः धारय तेजसा इति ते स्तुवन्ति इत्युक्ते तेजसा धारयतु बलम् इति ब्रह्मतेजः इदानीं क्षिप्तं किल तत्सर्वं कथं धारयतु भवान् इत्युक्ते भवतः बलात् भवतः तेजसा एव धारयतु बलेन भवतः ब्रह्मबलेन ब्रह्मबलं धारयतु इति ते स्तुतिं कुर्वन्ति निगृहीतः त्वया ब्रह्मन् विश्वामित्रः महाबलः इत्युक्ते विश्वामित्र is defeated. That's what they praise him. निगृहीतः इत्युक्ते he is conquered. He has nothing more to do is what they praise him. Nigruhitah tvaya brahman vishwamitrah mahabalaha iti te vadanti. So what it means is Vishwamitra won the battle. Vasishtha won the battle. Vishwamitra lost it. That is what Nigruhitah Vishwamitraha. That is the meaning of it. Arakshakaha Nigrunnati Choram. Choraha Nigruhitaha Arakshena iti vakyamasti. तथैव निगृहीतः त्वया ब्रह्मन् विश्वामित्रः महाबलः अमोघं तव बलं श्रेष्ठा वसिष्ठा लोकाः सन्तु गतव्यताः with you the lokas are all gatavyataha means they are not perturbed anymore with your help means you conquered it therefore the worlds are safe because of you is what they say. And because of Vishwamitra, the worlds were not safe. Iti artha asti atra. Eva muktaha mahateja shamam chakre mahatapaha Vishwamitro vinikrutaha vinishvasya idam abravit vinishvasya yada yada kashtam agacchati tada tada nishvasam kurvanti kila iti vinishvasya idam abravit विनिकृतः विश्वामित्रः एव मुक्तः महातेजा शमं चक्रे महातपाः इदानीं this is a wonderful statement. What he says is he gets so mad at this entire balam that he thought he is so powerful, suddenly he feels that he is not powerful. So how sad it becomes when one feels that the strength I have is powerful and suddenly they think all the strength I had is worthless. When that feeling comes, tada kim bhavati, oh, etat kshatriya balam aham yat chintitavan tat sarvam vyartham iti maktva dhik balam kshatriya balam iti swam nindam karoti. Dhik balam kshatriya balam iti swasya nindam karoti Vishwamitraha. Itat ativa very, very powerful statement, this one. Bhavantah krupaya anuvadanti tat kinchit aham vadami bhavantah anuvadantu, because this is the ultimate highlight of this chapter for his conclusion. Vadami bhavantah anuvadantu Digbalam Kshatriya Balam Brahma Tejo Balam Balam
if there is a real strength, it is Brahma Tejo Balam is the only one that is the best, because he figures it out. Ekena Brahma Dandena Sarvastrani Hatani Me. Just by one single-handed Brahma Dandam, everything is destroyed. In Mahabharata, this second sentence is like this: Bala Bale Vinishchitya Tapa Eva Parambalam. So after examining what is Balam and what is not strength, he determines that Tapo Balam is the best Balam. Tari कृपया एतत् वदन्तु दिग्बलं क्षत्रियबलं ब्रह्म तेजो बलं बलं दिग्बलं क्षत्रियबलं ब्रह्म तेजो बलं बलं पुनः महाभारते अस्ति बला बले विनिश्चित्य तप एव परं बलं महाबले विनिश्चित्य बला बले विनिश्चित्य बला बले विनिश्चित्य तप एव परं बलं तप एव परं बलम् अत्र अस्ति एकेन ब्रह्मदण्डेन सर्वास्त्राणि हतानि मे कृपया वदन्तु एकेन ब्रह्मदण्डेन सर्वास्त्राणि हतानि मे एकवारं दिग्बलं क्षत्रियबलं ब्रह्मतेजो बलं बलं दिग्बलं क्षत्रियबलं ब्रह्म तेजो बलं बलम् एवमस्ति एकेन ब्रह्मदण्डेन सर्वास्त्राणि हतानि मे एकेन ब्रह्मदण्डेन सर्वास्त्राणि हतानि मे धन्यवादः तदेतत् प्रसमीक्ष्य अहं प्रसन्न इन्द्रिय मनसः तपः महत् समास्थास्ये यत् वै ब्रह्मत्व कारणं ब्रह्मत्वं यथा भवति तादृश तपमहं करोमि इति चिन्तयति सः एवं गच्छति. So now he goes back to tapas again. What kind of tapas? Just like Vasishta, how can I get Brahmatva Karanam is what he investigates with that. So that is how he goes back to tapas again. So here, the lesson for all of us here is, what happens is in Ramayana and Mahabharata, the story is not ever outside. It is all within us. So that is the wonder of this genius of Valmiki and Vasishta. Every description that takes place outside, like a story, is not outside. It is all happening within us inside. What happens is, every day we encounter this problem of Vishwamitra and Vasishta within us. On one hand, our equipment inside, heart, mind, and soul, it says, take action, you are powerful. Like, you are in control, like the way Vishwamitra thinks. And on the other hand, patience and like Vishwamitra, like forgiveness is important. For example, somebody troubles you, you go hit that person or you forgive. So that is the question we encounter. Not only in that, like in many places, like we act as if we are ahankaram, ahankara bhavena we act. And then this Vishwamitra bhava and Vasishta bhava, both are within us. And this story will help us understand what is the real power within us. So there's so much depth in this story, and it cannot even be explained how the internal equipment takes place, but just listening to the story is beneficial for all of us, and it is extremely powerful. What to talk of, Ramasya eva etat uttamam asti, Arjunasya api uttamam bhavati. What to talk of all of us? The benefit of this story is just amazing. Astu agre gacchama. Tataha santapta hrudayah स्मरन् निग्रहमात्मनः अतः संतप्त हृदयः अतीव संतप्तः भवति विश्वामित्रः स्मरति निग्रहमात्मनः आत्मनः निग्रहः इत्युक्ते पराजयं वसिष्ठेन अहं
निगृहीतः इति कष्टम् अतीव अतः इति विनिश्वस्य विनिश्वस्य बहुवारं चिन्तयति पराजयं कृतवैरः महात्मना इदानीं he becomes the enemy of Vasishta कृतवैरः महात्मना स दक्षिणां दिशं गत्वा महिष्या सह महिषी इत्युक्ते the queen of the kingdom सः राजा आसीत् किल Vishwamitra, the king and the queen, they both go to south. Dakshinam disham gatva mahishya saha raghava tatapa paramam ghoram Vishwamitra mahatapa paramam ghoram tapaha tap tatapa ityukte tapyate tapati mahatapaha Vishwamitraha phalamulashanaha dantaha chachara paramam tapaha केवलं फलमूलम् अश्नाति खादति किमपि अन्यत् न किमपि खादति दान्तः दान्तः इत्युक्ते इन्द्रियनिग्रहं मनोनिग्रहं दमः शमः इति अध्यात्म भवति किल दमः इत्युक्ते दान्तः paramam tapaha. So just remember the paramam tapaha begins with damaha shantaha. Indriya nigraham, mano nigraham is the beginning. That is what is the difference. If you understand the bottom line, kaha bedaha, vasishta vishwamitra kaha bedaha iti chintayati chet tadeva bedaha asti. Vasishtasya indriyarteshu tasya nigraham asti. Etasya nigraham nasti. Atah eva darpam, ahankaram, ityadikam bhavati. Astrameva balam iti bahihi chintayati. Antarange yasya indriya nigraham bhavati tasya paramam tapayuktaha iti. Atah eva asmakam varge api now Vivek Mahodaya is there in our varga. He also is like that. He practices dantaha paramam tapaha. He also does that. And we all enjoy the, the fruits of money and everything. So Vivek Mahodaya in our class is like that. He tektva sarvam dhanam sarvam tektva paramam tapaha saha api karoti idanim. Tadeva nityam balam nija balam tadeva asti. Adhyatmikam api tadeva uttamottamam asti. Ataha idanim Vishwamitra api tadeva karoti. Atasya jagnire putraha kalam kalena gachata kalena tasya putraha api bhavanti Vishwamitrasya. Atra bahu kalam atra ushitavan iti karanat. Satya dharma parayanaha jagnire ityukte jayante putraha jayante jananam prapnuvanti. Namaha namani putranam namani havishpandaha madhushpandaha drudanetraha maharataha पूर्णे वर्षसहस्रे तु ब्रह्मा लोकपितामहः एवं वर्षसहस्रं यावत् तपः करोति विश्वामित्रः अनन्तरं ब्रह्मा आगच्छति अब्रवीत् मधुरं वाक्यं विश्वामित्रं तपोदनं वर्षसहस्रम् अनन्तरं ब्रह्मा प्रत्यक्षं भवति इत्युक्ते ब्रह्म तपः तथा करोति चेत् किं वदति ब्रह्मा तपोधनं विश्वामित्रं किं वदति वाक्यं जिता राजर्षिः लोकाः जिताः इति वदति हे राजर्षि लोकाः जिताः इति वदति सामान्य लोकाः न राजर्षि लोकाः जिताः कथं तव तपसा ते तपसा तपोबलेन भवान् जयं प्राप्तवान् राजर्षि लोकान् अपि इति वदति इत्युक्ते इदानीं भवान् राजर्षिः अभवत् इति प्रशंसां करोति हे कुशिकात्मजा इति वदति पश्यतु अत्र तपोबलं किं करोति अतीव तदेव बलम् अस्ति परन्तु जनाः तत् न जानन्ति ते चिन्तयन्ति बहिः ये वस्तूनि भवन्ति तत्रैव बलम् अस्ति धनबलं एवं राज्यम् इत्यादिकं ते चिन्तयन्ति अतः एव
श्रेष्ठाः ये जनाः तपोबलम् आश्रित्य ध्यानं कुर्वन्ति इति अत्रापि पाठः अस्ति। तपसा कुशिकात्मजा अनेन तपसा त्वां हि राजर्षिः इति विद्महे। अनेन तपसा, अनेन कारणेन, अनेन तपसा त्वां हि राजर्षिः इति वयं जानीमः इदानीम् इति प्रशंसां करोति। एवमुक्त्वा महातेजा जगाम सह दैवतैः तथा गच्छति। त्रिविष्टपं ब्रह्मलोकं लोकानां परमेश्वरः। स्वर्गं त्रिविष्टपम् इत्युक्ते स्वर्गं, ब्रह्मलोकमपि लोकानां परमेश्वरः। विश्वामित्रोऽपि तच्छ्रुत्वा ह्रिया किञ्चित् अवाङ्मुखः। इदानीं भक्तिः, ह्रिया, लज्जा, अवाङ्मुखः उत्तमगुणाः आगच्छन्ति। पूर्वं दर्पं, मानं, अहङ्कारं तत् सर्वम् आसीत् पूर्वं। परिवर्तनं. The power of this story is also another power. If a person like Vishwamitra can change, that inspires all of us also. So that is another. There's so many powerful stories in this. Like they are all spring up when we are in meditation or something. But if you get a chance, please read this story again and again. This story is extremely powerful. Dukkhena mahata vishtah swamanyuhu idam abravit. Dukkhena mahata avishtaha tapascha sumahat tapam rajarshihi iti mam viduhu. Idanim tasya purvamapi dukkham asit kila. Manyuhu api asit. Katam aham mama balam katam nasti. Aham chintitavan aham mama balam asti iti chintitavan. Katam mama balam nasti iti purvam dukkham asit kila. Manyuhu api asit. Krodham api asit. Idanim संतोषेण दुःखेन क्रोधेन वदति सुमहत् तपमहं कृतवान् इदानीमहं राजर्षिः इति इदानीमपि न त्यजति सः तथा चिन्तयति तपश्च सुमहत् तपं तप्तं राजर्षिः इति मां विदुः देवाः सर्षिगणाः सर्वे नास्ति मन्ये तपः फलं तथा नास्ति अन्यत् इति तथा चिन्तयति। एवं निश्चित्य मनसा भूय एव महातपाः तपः चचार धर्मात्मा। इतोपि अधिकं तपः करोति सः। हे काकुत्स्था, हे राम, परमात्मवान् एतस्मिन्नेव काले तु सत्यवादी जितेन्द्रियः त्रिशङ्कुः इति विख्यातः इक्ष्वाकुकुलवर्धनः। तो त्रिशंकु स्वर्गम इदानीम अग्रिम कथा अस्ति, त्रिशंकु कथा अस्ति। तत् वयम् अग्रिम सप्ताहान्ते पठितुं शक्नुमः। त्रिशंकु कथा अतः इतः आरभ्यते। त्रिशंकुरिति विख्यात इक्ष्वाकुकुलवर्धनः तस्य बुद्धिः समुत्पन्ना यजेयमिति राघव गच्छेयं स्वशरीरेण देवतानां परां गतिम्। So he is a great Ikshvaku king. स्वशरीरेण स्वर्गं कथं गच्छेयम् इति यज्ञं कर्तुम् इच्छति सः। प्रथमं वसिष्ठं समाहूय कथयति, यत् चिन्तितं तत् कथयति। वसिष्ठः किं वदति? न, एतत् अशक्यम् इति वदति। अशक्यम् इति चाप्युक्तः वसिष्ठेन महात्मना प्रत्याख्यातः। So the proposal was rejected. Rejection is what is called pratyakhyatah. Vasishtena sa yayo dakshinam disham. Pratyakhyatah ityukte etat kartum ichchami ityukte na tat na shakyam iti pratyakhyanam prapnoti. This is a very good word, pratyakhyatah. Pratyakhyatah vasishtena sa yayo dakshinam disham. Tatah tat karma siddhyartam putran sasya gato nrupaha. But he wants to finish his task, karma siddhyartam. He wants to accomplish his task. Vasishtasya putran sharanam gacchati. Putran stasya gataha nrupaha vasishtaha. Vasishta's putras are called vasishtaha. So he goes to them, and then we'll look at that in the next class. So what chapter are we in?
सप्तपञ्चाशः सर्गः तदा आरभ्य पुनः पठिष्यामः मङ्गलश्लोक। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरि ओं, नमो नमः। धन्यवादः। धन्यवाद धन्यवादः महोदय। धन्यवादः महोदय। धन्यवाद। धन्यवादः महोदय।